हरे कृष्णा, राधे राधे। आप सभी भक्तों का हमारे इस YouTube चैनल में हार्दिक स्वागत है। आज की वीडियो में आप सुनेंगे श्री लक्ष्मी कवच स्तोत्र। तो माँ महालक्ष्मी का अपने मन में ध्यान करते हुए इस कवच का श्रवण करते हैं। श्री लक्ष्मी कवचम लक्ष्मी में चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्री स्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्ष मालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेत् नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या द्वौ मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी में चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्ष मालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेत् नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं
शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत्
मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद वा पाठयेद वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनादधारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं। शृणुयादयः शुद्धबुद्ध्या द्वौ मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते। पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद वा पाठयेद वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनादधारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं। शृणुयादयः शुद्धबुद्ध्या द्वौ मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते। पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं
भीतिविनाशनं चैव त्रिचुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचना कुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके। यः पठेत् नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिचुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचना कुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके। यः पठेत् नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा
हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद वा पाठयेद वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय मां महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद वा पाठयेद वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी।
आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद वा पाठयेद वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद वा पाठयेद वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः
सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या द्वौ मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद् वा
पाठयेदवापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनादधारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं। शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्यते। पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिचुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनादधारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं। शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्यते। पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिचुलोकेशकीर्तितं
भुर्जपत्रे समालिख्यं रोचना कुम्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके। यः पठेत् नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या द्वौ मासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके। स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी। कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु। कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेश कीर्तितं। भुर्जपत्रे समालिख्यं रोचना कुम्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके। यः पठेत् नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या द्वौ मासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके। स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी।
कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या द्वौ मासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय मां महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या द्वौ मासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी।
आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनादधारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनादधारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः
सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पासाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुञ्चते सर्वसङ्कटात्। फलश्रुतिः कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषुलोकेशकीर्तितं भुर्जपत्रे समालिख्यं रोचनाकुङ्कुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद् यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद् वा पाठयेद् वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयादयः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भुर्जपत्रे च अथवा ताडपत्रके स्थापये नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद् वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवशेद ध्रुवम्। जय माँ महालक्ष्मी। श्री लक्ष्मी कवचम संपूर्णम्।